हरि ओम श्री गुरुभ्यो नमः श्री गणेशाय नमः। ओम सहस्रशिरसा पुरुषः सहस्राख्य सहस्रपात स भूमिं सर्वतः स्मृत्वा तिष्ठदशाङ्गुलं पुरुषैवेदं सर्वं चतुर्थं यच्च भाव्यं भूतामृततो शेषानुचदन्नेनातिरोहति तावानस्य महिमा तुज्यायंश पुरुषः पादस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादुर्ध्वोदितपुरुषः पादस्येह भवत्पुनः ततो विश्वम्यक्रामश्चासनानसने अभि ततो विराट जायत विराजो अधिपूरुकः स जातो अतिरेचित पश्चाद्भूमिमथो पुरः तस्माद्यज्ञाश्च बहुत संभृतं पृषदाज्यं पशुतां चक्रिवायव्यानारण्यग्राम्याश्च तस्माद्यज्ञा च बहुत रुचस्सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मादजायत तस्मादस्प अजायन्त जेकिचो भयादतः गावोः जज्ञिरे तस्मा जाता अजावय तं यज्ञं वर्षि प्रोख्यन पुरुषं जातमग्रतः तेन देवा यजन्त सद्या ऋषयश्च ये जतपुरुषं व्यदधुः कतिधाव्यकल्पयन मुखं किमस्यात् किं बाहु किमुरुपाद उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकुरुतः उरुतजस्य च वैश्य पद्भ्यागं शूद्रजायत चंद्रमा मनसो जातो चक्षुः सूर्यो जायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासितन्तरिक्षं शिश्नोद समवर्तत पद्भ्यां भूमिदिशश्रोत्रां तथा लोकाकल्पयन् जतपुरुषेण हविषा देवा यज्ञमतन्मत वसन्तोऽस्यासितज्यं ग्रीष्मैद्म शरद्दविः सप्तास्यासन्नपरिधय स्त्रीः सप्तसमिधः कृताः देवाय यज्ञतमानः बध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवाः हस्तानि धर्माणि प्रथमान्यासन्नः देहनाकं महिमानः सचन्त तत्र पूर्वे साध्याः सन्ति देवाः। ॐ स्वस्ति नो इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ पयः पृथिव्यां पयो खधीषु पयो दिव्यन्तरिक्षे पयोधा पयस्पतिः प्रदिशः सन्तु मयङ्म। ॐ विष्णुरराटमसि विष्णुः स्नप्तेस्त विष्णुः शिवरसि विष्णुः ध्रुवसि वैष्णवमसि विष्णवेत्वा। ॐ अग्निदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता आदित्य देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवते इन्द्रो देवता वरुणो देवता। ओम सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः। कालाय नमो कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः। सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो थघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मेऽस्तु सदाशिव। ॐ द्यौः शान्ति अन्तरिक्षं शान्तिः पृथिवी शान्ति आपः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्मं शान्ति सर्वगुं शान्ति शान्तिरेव शान्तिः सामा शान्तिरेधियों शान्ति शान्ति शान्तिः सुशान्तिर्भवतु सर्वारिष्टशान्ति भवतु। कालहर दुःखहर कण्टकहर हर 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 महादेव। पार्वतीपतये नमः।